सर्वेभ्यः नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। 19 श्लोकः। मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम् स सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम्। पदच्छेदः। मुखं बिन्दुं कृत्वा कुचयुगम् अधः तस्य तदधः हरार्धं ध्यायेत् यः हरमहिषि ते मन्मथकलां सः सद्यः संक्षोभं नयति वनिता इति अतिलघु त्रिलोकीम् अपि आशु भ्रमयति रवीन्दुस्तनयुगाम्। अन्वयः। हे हरमहिषि, मुखं बिन्दुं कृत्वा तस्य अधः कुचयुगं तदधः हरार्धं ते मन्मथकलां यः ध्यायेत् सः सद्यः वनिताः संक्षोभं नयति इति अतिलघु रवीन्दुस्तनयुगां त्रिलोकीम् अपि आशु भ्रमयति। कामकलारूपं ध्यानं तस्य सर्वजनवश्य सिद्धिप्रदं फलं च आह। मादनप्रयोगः अयम्। हे हरमहिषि, मुखं बिन्दुं कृत्वा तस्य अधः कुचयुगं कृत्वा तदधः हरार्धं कृत्वा तत्र ते मन्मथकलां यः ध्यायेत् सः सद्यः वनिताः संक्षोभं नयतीति यत् तत् अतिलघु किन्तु रवीन्दुस्तनयुगां त्रिलोकीमपि आशु सः भ्रमयति। हे हरमहिषि इति सम्बुद्धौ सम्बोधन प्रथमाया। हरः शिवः, महिषी पट्टमहिषी महिषस्य कृताभिषेकस्य नृपस्य पत्नी। हरस्य सदाशिवस्य महिषी जाये महादेव प्रिये महेशपत्नी हे भवानी। मुखं बिन्दुं कृत्वा मुखं वक्त्रं बिन्दुं कृत्वा बिन्दुरूपं कृत्वा ध्यात्वा चिन्तयित्वा श्रीचक्रस्य बिन्दुस्थाने देव्याः मुखं ध्यात्वा इत्यर्थः। बिन्दुं परमेश्वर्याः मुखत्वेन प्रकल्प्य ध्यात्वा तस्य अधः तस्य मुखस्य अधः अधस्तात् मुखरूपेण ध्यातस्य बिन्दोः अधः कुचयुगं कृत्वा कुचयोः युगं कुचयुगम् अधोवर्ति बिन्दुद्वये स्तनद्वयं ध्यात्वा कुचयुगतया ध्यात्वा तदधः तस्य कुचयुगस्य अधः अधः प्रदेशे हरार्धं कृत्वा अर्धं हरस्य नाम शक्तिम् इति परस्परं रममाणम् अर्धनारीश्वर स्वरूपं ध्येयम् इति। हरार्धपदेन अधोमुख त्रिकोणयोनिः उच्यते इत्यपि सम्प्रदायः अस्ति। अतः योनिं ध्यात्वा यः साधकः जनः तत्र तत्र इति अध्याहर्तव्यम्। ते भवत्याः तव भवत्सम्बन्धिनीं मन्मथकलां मन्मथः कामः
तस्य कला एव कला रतिः तद्रूपां त्वां मदनबीजं कामराजबीजम् इत्यर्थः। मन्मथशब्देन क्लीमिति बीजस्य ईकाररूपस्वरं ध्यायति इति आगमशास्त्रे। कामकलां कामबीजस्य कलाम् अस्य श्लोकस्य अधुना वयं वाच्यार्थमेव अवगच्छामः। ये इतोपि पठितुम् इच्छन्ति तैः तन्त्रशास्त्र आचार्येभ्यः विषयः ज्ञातव्यः, गुरुमुखात् ज्ञातव्यः। यः ते मन्मथकलां ध्यायेत् चिन्तयेत्। तव मन्मथकलां कथं कृत्वा ध्यायेत्? मुखं बिन्दुं कृत्वा तस्य अधः कुचयुगं ध्यात्वा तदधः हरार्धं कृत्वा तत्र ते मन्मथकलां ध्यायेत्। यत् प्रथमं मुखं तदधः कुचौ तदधः वराङ्गमिति। सः साधकः। सः कः? यः मन्मथकलां ध्यायेत् सः सद्यः इदानीमेव तत्क्षणं वनिताः स्त्रियः तरुणीः द्वितीया विभक्तौ बहुवचनं रूपं। वनिताः संक्षोभं सर्वजगत्संक्षोभं चित्तविकारं कन्दर्पजनित चित्तविक्लवं नयति। नयतीति प्रापयति वशं नयति इति शब्दः क्रियाविशेषणद्योतकः। इति यत् अतिलघु अतितुच्छम् अतिफल्गु अत्यल्पं फलमेतत्। किन्तु सः रवीन्दुस्तनयुगां त्रिलोकीमपि आशु भ्रमयति। रवीन्दुस्तनयुगां रविश्च इन्दुश्च रवीन्दू रवीन्दू सूर्यचन्द्रौ तौ एव स्तनौ तयोः युगं युग्मं यस्याः सा तां रवीन्दुस्तनयुगां। सूर्यचन्द्रमसो एव स्तनयुगं यस्याः तां। स्तन्यपानेन शिशोः पोषणं भवति। एवमेव सूर्यश्च चन्द्रश्च सर्वेषां पोषणं कुरुतः। रवीन्दुस्तनयुगां त्रिलोकीमपि त्रिभुवनमपि त्रयाणां लोकानां समाहारः त्रिलोकी। कथं भूतां त्रिलोकीं? रवीन्दुस्तनयुगां त्रिलोकीम् अपि भुवनत्रयमपि सः साधकः आशु शीघ्रं भ्रमयति चालयति व्यामोहयति। तामपि त्रिलोकीमपि वशीकरोति क्षोभयति। त्रिकोणध्यानेन सूर्यचन्द्ररूपं स्तनद्वयरूपां त्रिलोकीरूपां कामिनीमपि व्यामोहयति इति। त्रैलोक्यस्य अपि भ्रमं नयति इत्यर्थः। जनान् मोक्षमार्गं प्रति आकर्षयितुम् एतादृशीं फलसिद्धिं सूचयन्ति आचार्याः। आरम्भे फलं विचिन्त्य आध्यात्मिकविषयान् आचरति चेदपि अग्रे अग्रे तस्य जनस्य विषयेषु विरक्तिः भवति। कुमार्गतः सन्मार्गं प्रति आकर्षयितुमेव फलश्रुति कथनम् इति अवगन्तव्यम्। यथा जननी पुत्राय मधुरेण मिश्रितम् औषधं ददाति, अथवा इदम् औषधं पीयते चेत् मधुरं दास्यामि इति प्रलोभनेन औषधं पाययति, तथा बहुषु तान्त्रिकग्रन्थेषु अयं मादनप्रयोगः प्रतिपादितः अस्ति। साधकः त्रिकोणे बिन्दुस्थाने साध्यायाः वक्त्रं ध्यात्वा तदधः अधस्तात् कुचयुगं ध्यात्वा तत् कुचयुगद्वयस्य अधस्तात् योनिं विचिन्त्य तत्र वक्त्र कुचद्वय योनिषु
प्रधानाङ्गेषु मारबीजं सञ्चिन्त्य आत्मनः तादात्म्यं सम्पादयेत्। हे शिवपत्नि, तव मुखं बिन्दुस्थानमिव, तस्य अधः स्तनयुगम्, तस्य अधः योनिं च क्लीमिति कामराजबीजं यः ध्यायति तस्य सकलस्त्रीवशीकरणं भवति। तत् अल्पफलं, यतः सूर्यचन्द्रस्तनयुगा त्रिलोकी अपि तस्य वशीभूता भवति। तर्हि अन्येषां किं वक्तव्यम् इति। मुखादि ध्यानपूर्वकं मन्मथकला ध्यानं यः करोति तस्य आशु त्रैलोक्यमपि वश्यं भवति इति संक्षेपः। श्लोकः। मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम्, स सद्यः संक्षोभं नयति वनिता इत्यतिलघु, त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ओं। श्री गुरुभ्यो नमः। हरिः। धन्यवादः।